पापोऽहम् पापकर्माहम् पापात्मा पापसम्भवः त्राहि माम् पार्वतीनाथ सर्वपापहरो भव मन्त्रहीनम् क्रियाहीनम् भक्तिहीनम् सदाशिव यत्पूजितम् मया देव परिपूर्णम् तदस्तु मे पापोऽहम् पापकर्माहम् पापात्मा पापसम्भवः त्राहि माम् पार्वतीनाथ सर्वपापहरो भव मन्त्रहीनम् क्रियाहीनम् भक्तिहीनम् सदाशिव यत्पूजितम् मया देव परिपूर्णम् तदस्तु मे पापोऽहम् पापकर्माहम् पापात्मा पापसम्भवः त्राहि माम् पार्वतीनाथ सर्वपापहरो भव मन्त्रहीनम् क्रियाहीनम् भक्तिहीनम् सदाशिव यत्पूजितम् मया